असौकर्यं ये वक्तारः सन्ति तेषां भवति, ततोपि अधिकम् असौकर्यं नाम पूष्णस्थली कूर्मलीला सञ्चालकेन कर्तव्या। अस्तु, इदानीम् अहं सद्यः प्रार्थये श्रीमन्तं दिनेश कामत् महोदयं कृपया। मम उत्थानात् पूर्वमेव समयः कर्तितः पश्यते इति आदरणीयाः ज्येष्ठाः आत्मीयाः संस्कृतबान्धवाः भगिन्यस्तु, अहं तथा शास्त्रज्ञः संस्कृतज्ञः नास्मि। अहं विज्ञानक्षेत्रतः अस्मि। संस्कृतभारतीं प्रविश्य श्रवणं भाषणं पठनं लेखनं नास्ति, श्रुत्वा श्रुत्वा एव मम संस्कृतभाषणम् अस्ति। दोषाः भवन्ति चेत् क्षन्तव्यः अहम्। बान्धवाः, भविष्यं संस्कृताश्रितम्। अहम् एज ए लेमन सामान्य जनरूपेण नित्यप्रवासी आदेशे विदेशेषु अपि प्रवासं कुर्वन् अस्मि संस्कृतभारती संघटनकार्यदृष्ट्या। यत्किमपि अहं दृष्टवान् तस्य अनुभवस्य बलेन अहं वदन्नस्मि, न तु अन्य अध्ययनं मम। भविष्यं संस्कृताश्रितं। केषां भविष्यं? संस्कृतज्ञानां भविष्यं। ते तु संस्कृताश्रिताः एव। संस्कृतछात्राः न सन्ति चेत् विद्यालये शिक्षकस्य नियुक्तिः किमर्थं भवति? इदानीं बीजवृक्षन्यायः। वयं वदामः यावत्पर्यन्तं शिक्षकः नास्ति छात्राः न आगच्छन्ति, किन्तु यावत्पर्यन्तं छात्राः एव न सन्ति पठितुं शिक्षकस्य नियुक्तिः किमर्थम्? इदानीं कर्णाटके एकप्रयोगरूपेण निजीविद्यालयेषु संस्कृतस्य प्रारम्भः भवेत् इति वयं नूतनप्रयोगं, शिक्षकाः न सन्ति इति ते वदन्तः सन्ति, छात्राः अपि नागच्छन्ति, शिक्षकाः न सन्ति। शिक्षकनिर्माणं वयं कृत्वा दद्मः, छात्रान् भवन्तः आनयन्तु। कोरोना समये जनाः संस्कृतं प्रति महता प्रमाणेन आगतवन्तः। गतवर्षद्वयाभ्यन्तरे संस्कृतभारत्या 1,50,000 जनाः नूतनाः पठिताः। IIT रूड्की संस्कृतभारती मिलित्वा सर्टिफिकेट कोर्स आरब्धम्। JNU तथा संस्कृतभारती मिलित्वा सर्टिफिकेट कोर्स वयम् आरब्धवन्तः। एवं विभिन्नेषु विश्वविद्यालयेषु, इत्युक्ते संस्कृतं जनाः इच्छन्ति, संस्कृतं प्रति तेषाम् इदानीम् आगमनं जायमानम् अस्ति। आधुनिकाः सॉफ्टवेयर जनाः, उदाहरणार्थम् इन्फोसिस, विप्रो, ऑरेकल इत्यादि संस्थानेषु संस्कृतभारत्याः कक्षाः आरब्धाः। वयम् ऑनलाइन इति यदा गूगल फॉर्म प्रेषयामः, लिंक प्रेषयामः, अनुक्षणं देशस्य विभिन्नराज्येभ्यः विदेशेभ्यः अपि छात्ररूपेण आगच्छन्ति इति। इदानीं छात्ररूपेण आगन्तुं सिद्धाः सन्ति, किन्तु तेषां प्रेरणम् अस्माकं दायित्वं संस्कृतज्ञानं। तद् नास्ति चेत् न भवति। उदाहरणार्थं तिरुपतौ विश्वविद्यालयपक्षतया 60 विद्यालयेषु, विश्वविद्यालयं परितः विश्वविद्यालयछात्राणां द्वारा तत्र विभिन्न बालसंस्कारकेन्द्राणि आरब्धानि। सहस्रजनाः छात्राः बालसंस्कारकेन्द्रे श्लोकानाम् अभ्यासार्थं, सम्भाषणस्य अभ्यासार्थम् आगच्छन्तः सन्ति। तेषु विद्यालयेषु, निजीविद्यालयेषु इदानीं संस्कृतविषयाः
समाजस्य अभियाचना डिमाण्ड् कारणेन संस्कृत विषयः आरब्धः। तद् वयं न कुर्मः चेत् केवलम् एतादृश सेमिनार् मध्ये उपविश्य केवलं भाषणं श्रवणं भवति, एतेन बहु प्रभावः न भवति। तदर्थं छात्रसंख्या वर्धनीया, तदा एव संस्कृतज्ञानां भविष्यं तद् यद् आवश्यकं तद् भविष्यति। द्वितीयं, भारतस्य भविष्यं संस्कृताश्रितं वा न वा इति। संस्कृतं विहाय वयं गत 70 वर्षाणि दृष्टवन्तः भारतस्य किं जातम् इति। भारतस्य भारतत्वं संस्कृते अस्ति। भा यां रतम् इति भारत। भा प्रभा विभा प्रकाशः, ज्ञानप्रकाशे रतम् इति। अहं केवलम् अत्र ये छात्राः सन्ति तेषां कृते एकं प्रश्नं प्रष्टुं कुतूहलकारणेन इच्छामि। अस्मासु पाण्डुलिपिग्रन्थं मैन्युस्क्रिप्ट् अहं दृष्टवान् अस्मि इति के सन्ति हस्तमुन्नयन्तु। कुलपतयः कृपया पश्यन्तु। पाण्डुलिपिग्रन्थं दृष्टवन्तः इति अत्र संस्कृतछात्राः सन्ति। तेषु कति जनाः संस्कृतछात्रेषु इत्युक्ते केवलं 4-5 जनाः। वयं वदामः संस्कृतं वयं वदामः संस्कृतं ज्ञानस्य भाषा, संस्कृते किं नास्ति, नासा मध्ये चलति, तत्र पाण्डुलिपिग्रन्थानाम् अध्ययनं चलति इति वाट्साप् सन्देशम् अग्रे वयं सर्वे अपसारितवन्तः। पाण्डुलिपिग्रन्थाः, डू यू नो, देयर आर 45 lakh manuscripts in Sanskrit। 45 लक्ष पाण्डुलिपिग्रन्थाः सन्ति। ज्ञानं विज्ञानसहितं, चतुर्वेदाः, पुराणानि, सर्वोपनिषदः, रामायणं, भारतं, गीता, सद्दर्शनानि संस्कृते एव सन्ति। That is just 5%. 95% गणितशास्त्रग्रन्थाः, खगोलशास्त्रग्रन्थाः, योगग्रन्थाः, नाट्यशास्त्रग्रन्थाः, चतुष्षष्टिकलाः, कलासम्बद्धग्रन्थाः, समाजशास्त्रग्रन्थाः, अर्थशास्त्रग्रन्थाः, एतादृशज्ञानभण्डारः अस्ति। भवन्तः जानन्ति किं? भारतात् बहिः 40 देशेषु 254 विश्वविद्यालयेषु संस्कृतस्य अध्ययनं चलति। अमेरिका, केनडा मध्ये, जर्मनी, यूके मध्ये, ऐर्लैंड, स्कॉटलैंड मध्ये, सऊदी अरेबिया, दुबई, अबुधाबी मध्ये, ऑस्ट्रेलिया, न्यूजीलैंड मध्ये, मलेशिया, सिंगापुर मध्ये एवं विश्वे विभिन्नेषु देशेषु संस्कृतस्य अध्ययनं चलति। देयर आर 5 lakh manuscripts in different countries outside भारत। भारतात् बहिः 5 लाख पाण्डुलिपिग्रन्थाः तत्र तेषाम् अध्ययनं चलति। संस्कृतस्य इदानीं भारते एतादृशं ज्ञानम् अस्ति, किन्तु भारतीयाः वयम् इदानीमपि पृच्छामः संस्कृत लेने से क्या होगा? आपको बैलगाड़ी जमाना ले जाएगी। संस्कृते किम् अस्ति वयं न जानीमः, संस्कृतज्ञाः एव न जानीमः। एषा अद्यतनी स्थितिः अस्ति। संस्कृतं किमर्थं? ज्ञानार्थं संस्कृतं। वयं तु भारतीयाः, यथा जर्मनी देशे जर्मन् एव, अन्य भाषा न चलति। न अहम् आङ्ग्लभाषां जानामि, फ्रेञ्च् भाषा, भवतः फ्रेञ्च् आङ्ग्लभाषा सर्वं यूरोप् मध्ये एव, यूरोपियन् भाषा, ऐरोप्य भाषा। किन्तु
जर्मनी मध्ये जर्मन भाषा, फ्रांस मध्ये फ्रेंच भाषा एव, इंग्लैंड मध्ये इंग्लिश भाषा एव भारतस्य भाषा। अनुक्षणम् इतस्ततः पश्यामः तमिळ्नाडु राज्यस्य, तेलुगु तेलंगाना आंध्रप्रदेशस्य, गुजरातस्य गुजराती, मराठी महाराष्ट्रस्य, एवं एकैक राज्यस्य एका भाषा। भारतस्य विशेषता विविधता, किन्तु भारतस्य एकता, भाषा सामरस्यार्थं संस्कृतं। भारतस्य भविष्यं भाषा समरसतायाम् अस्ति। समरसता भवने, अंबेडकर भवने, समरसता भवने वयं स्मः। भाषा समरसतार्थं संस्कृतं भारतस्य भाषा। संस्कृतम् अन्य भाषाभिः सह एव संस्कृतस्य वर्धनं भवति। उदाहरणार्थं वदामि, लेटेस्ट् उदाहरणं, कर्णाटके कन्नड भाषा अनिवार्या इति कृता उच्चशिक्षायाम्। अनुक्षणम् इदानीं कन्नडम् अनिवार्यं, तत्र भाषाद्वयमेव अस्ति। एकं तु आङ्ग्लभाषा, भवान् अनिवार्यं करोतु न करोतु आङ्ग्लभाषां तु पठन्ति एव। अन्य कन्नड भाषा अनिवार्या कृता। हिंदी पठितारः के, संस्कृत पठितारः के, तमिळ् मलयाळम् इत्यादि भाषा सामरस्यार्थम् इदानीं प्राथमिकशिक्षा मातृभाषया राजभाषया भवतु उत्तममेव, किन्तु उच्चशिक्षा तत्र भाषानाम् अनिवार्यता न स्यात्। किन्तु भाषाः पठनीयाः, भाषाद्वयम् अस्तु, भाषाद्वयं पठतु, चयनं भवतः। आङ्ग्लभाषायाः अनिवार्यता इदानीं गता नूतनशिक्षानीतौ आङ्ग्लभाषा अनिवार्या नास्ति, किन्तु आङ्ग्लभाषां जनाः स्वीकुर्वन्ति। आङ्ग्लभाषया विना मेरे रोजी रोटी की भाषा है, तो जनाः कन्नडम् अनिवार्यं कृतम्। अनुक्षणं कन्नडं संस्कृतज्ञाः, हिंदी तमिळ् शिक्षकाः सर्वे अपि तेषां रोजी रोटी प्रश्नः। अनुक्षणं ते आन्दोलनम् आरब्धवन्तः, न्यायालयं गतवन्तः। तदा कन्नडजनानां केचन संस्थानां तेषां तर्कः आसीत्, संस्कृत लास्ट सेंसस संस्कृत बोलने वाले मातृभाषी लोग कितने थे? 24,700। इसको 300 करोड़ आप दे रहे हैं, हम तो 7 करोड़ हैं। 7 करोड़ बोलने वाले कन्नड़, 7 नहीं 6 करोड़ बोलने वाले कन्नड़ लोगों को आप 25 करोड़ क्यों दे रहे हैं? तर्कः संस्कृत बोलने वाले नहीं हैं, इसको इतना क्यों ग्रांट? बताइए। तमिळनाडु एक मुख्यमंत्री एतदेव उक्तवान्, संस्कृत मातृभाषी जनाः 24,700, 7 कोटि तमिळ् जनाः स्मः वयं। तमिळ् भाषार्थं क्लासिकल लैंग्वेज तमिळ्, द ओल्डेस्ट रिचेस्ट लैंग्वेज, सत्यमेव न इति न। बान्धवाः, संस्कृतम् अन्य भाषाश्रितं, तदर्थं संस्कृत विश्वविद्यालयेषु केवलं संस्कृतस्य अध्ययनं न, तत्र अन्य भाषाणाम् अपि संस्कृतेन सह अहं चिन्तयामि डिग्री लेवल मध्ये वयं शास्त्री इति वदामः, BA इति वदामः, तत्र यदि वयम् अन्य भाषाः अन्य विषयाः इदानीं केवलं संस्कृतम् एकं मॉडर्न सब्जेक्ट इति इदानीम् अस्ति। अहं चिन्तयामि संस्कृतस्य अध्ययने छात्राः रक्षणीयाः, वर्धनीयाः चेत् अस्माभिः सर्वैः चिन्तनीयं। विशेषतया कुलपति शिक्षावेत्ताः ये सन्ति तैः चिन्तनीयं 50-50, संस्कृतं शास्त्रस्य 50, अन्य विषयानां 50। इत्युक्ते यः कोऽपि शास्त्री अथवा BA अध्ययनं करोति, तदनन्तरं MA मध्ये तस्य कृते इदानीम् आचार्य केवलं संस्कृतं पठति, शिक्षकवृत्तिं विहाय अन्य मार्गः एव नास्ति। तस्मिन् स्थाने
एषः शास्त्रमपि पठितवान्, सः आचार्यमपि कुर्यात्, नो चेत् सः अर्थशास्त्रं स्वीकृत्य अध्ययनं कुर्यात्, भाषाशास्त्रं स्वीकृत्य कुर्यात्, अन्य मैथमेटिक्स स्वीकृत्य अध्ययनं कुर्यात्, योगं स्वीकृत्य सः पोस्ट ग्रेजुएट भवेत्, रिसर्च अपि। इदानीम् उदाहरणार्थं वदामि, अस्माकं संस्कृतस्य रिसर्च कीदृशं रिसर्च चलति? रोमियो जूलियट, दुष्यन्त शकुन्तला प्रणयस्य तुलनात्मकम् अध्ययनम्। बान्धवाः, एतेन यः PhD करोति तस्य ज्ञानं वर्धते किम्? संस्कृतस्य प्रतिष्ठा वर्धते किम्? अन्यः यः कोऽपि रिसर्च करोति, उदाहरणार्थं गतवर्षे नोबेल पुरस्कारं जपान देशस्य एकः वैज्ञानिकः प्राप्तवान्। सः उक्तवान्, पक्षे एकवारम् उपवासकरणं स्वास्थ्यवर्धकम् इति उक्तवान्। नोबेल पुरस्कारः तदर्थम्। अनुक्षणम् अत्र अस्माकं सर्वेषां स्टेटमेंट्स, भारते कोटि कोटि जनाः सहस्र सहस्र वर्षेभ्यः एकादशी उपवासं कुर्वन्तः सन्ति। बान्धवाः, एतद् पूर्वं भवन्तः डाटा आधारेण कथं तस्य परिणामः भवति इति किमर्थं न दर्शितवन्तः? भगवद्गीता सर्वेषां गृहे अस्ति। गीतायां तत्र मनुष्यस्य स्वभावत्रयं, सत् रजस् तमस्, तदनुगुणम् आहारः अपि सात्विक आहारः, राजसिक आहारः, तामसिक आहारः कः इति दत्तम्। वयं सात्विक आहारं ये स्वीकुर्वन्ति शतग्रहाणां, राजसिक आहारं स्वीकुर्वन्ति तादृश शतग्रहाणि, तामसिक आहारं स्वीकुर्वन्ति तादृश शतग्रहाणि। डेटा संग्रहणं कुर्मः, रिसर्च अस्मिन् विषये। एतस्य आहार स्वीकरणेन तेषां स्वभावः कीदृशः भवति, तस्य आधारेण PhD लिखामः इति चिन्तयतु। वयम् अन्यः कोऽपि लिखति, अनन्तरं वदामः न न ये तो भगवद्गीता में है। अरे भगवद्गीता में ये है, ये हम प्रकाशित करना चाहिए पहले तो गीता पढ़ने के लिए लोग आएंगे, नहीं तो गीता केवल पुण्य के लिए पढ़ेंगे। संस्कृत के छात्र तो गीता नहीं पढ़ेंगे। बान्धवाः, एतादृशं ज्ञानं संस्कृते अस्ति। ज्ञानार्थं संस्कृतं, भाषा समरसतार्थं संस्कृतम्, उच्च नीच भेदभाव निवारणार्थं भारतस्य समस्या अद्यापि स्पृश्य अस्पृश्य भेदभावः, जाति कलहः। वयं भारतीयाः इति संघटितरूपेण वयं कुत्रापि न दृश्यामः एव। अस्माकं जाति समरसतार्थं, उच्च नीच भेदभाव निवारणार्थं संस्कृतं वदन्ति वर्गविशिष्ट ब्राह्मणानां भाषा, पूजारीणां भाषा। का उक्तवान्? व्यासस्य माता का? वाल्मीकि कस्य समुदायस्य प्रतिनिधिः? भेड़ बकरी चराने वालों का बेटा कालिदास महाकवि बन सकता है? संस्कृतं कदा आसीत् एकवर्गस्य? संस्कृतं सर्वेषु, संस्कृतं सर्वत्र। भारतस्य भावैक्यार्थं संस्कृतं, मम वाक्यं न। अत्र आगमन समये तत्र पुरतः एव सेप्टेम्बर् 10, 1948 अंबेडकर वर्यः लेट संस्कृत बी द ऑफिशियल लैंग्वेज ऑफ इंडिया, भारतस्य संविधान रचना सभायां, राज्यांग रचना सभायां सः प्रस्तावमानीतवान्। अस्माकं नायकाः एतादृशाः आसन्, आङ्ग्लभाषा भारतस्य राजभाषा भवतु इति समर्थकाः आसन्। अंबेडकरः संस्कृतं भवतु। अंबेडकरः स ब्राह्मणः किम्? अंबेडकरः वदति, तम् अनुक्षणं पृष्टवन्तः केचन, भवान् किमर्थं संस्कृतस्य समर्थनं करोति?
आर्याणां भाषा वयं सर्वे द्राविडाः मूलनिवासिनः इत्यादि इत्यादि। सः उक्तवान्, कः उक्तवान् आर्याणां भाषा? अहं वेदानाम् अध्ययनं कृतवान् अस्मि। नागप्पशास्त्रिणः, मैसूरु नागप्पशास्त्रिणः मुम्बय्यां मां संस्कृतं पाठितवन्तः। वेदानाम् अध्ययनानन्तरं वदामि, आर्य इति बहिस्तात् आगतवन्तः। आर्यसिद्धान्तः एव कपोलकल्पितसिद्धान्तः। अम्बेड्कर् वाक्यं वदन्ति, संस्कृतं सर्वेषां राष्ट्रियभावैक्यार्थं संस्कृतम्। इतोपि 5 निमेषाः कृपया अनुमति। भारतस्य भावैक्यार्थं संस्कृतम्। तृतीय, विश्वस्य भविष्यं संस्कृताश्रितं। वैश्विकसमस्याः, इदानीं विवरणं न दास्यामि, केवलं वैश्विकसमस्यानां सूचीम् अहं वदामि। जागतिककलहः, पर्यावरणसमस्या, ग्लोबल् वार्मिङ्ग्, क्लैमेट् चेञ्ज्, असहिष्णुता। अहं यद् वदामि तदेव मम मतमेव श्रेष्ठम्, अन्यैः सर्वैः अपि नो चेत् अत्र भवितव्यं, नो चेत् मारणम् एव इति। इदानीं विश्वे वर्धमानसमस्या असहिष्णुता, सामाजिकस्वास्थ्यं, कुटुम्बविघटनं, पति पत्न्या सह, पत्नी पत्युः सह, पत्या सह मिलित्वा भवितुं न शक्नुतः, कीदृशी स्थितिः। माता पिता वृद्धौ इदानीं पुत्रेण सह न वृद्धाश्रमं गच्छन्तु। आधुनिकता इत्युक्ते न्यूक्लियर् फैमिलीस्, सिंगल पेरेंट फैमिलीस्। इदानीं तदपि नावश्यकं, लिव् इन् रिलेशन्शिप्। विवाहस्य कमिट्मेंट बद्धता किमर्थं? भवति मया सह आवां भवावः, आनन्देन भवावः। नो कमिट्मेंट, बाध्यता एव नास्ति। एतादृशी अवस्था इदानीं विश्वे सर्वत्र। विश्वस्य वेस्टर्नैजेशन् इस् मॉडर्नैजेशन्। पाश्चात्यानाम् अनुकरणमेव आधुनिकीकरणम् इति मत्वा भारते अपि पढ़े लिखे लोग धावन्तः सन्ति। एतादृशी दुरवस्था, कुटुम्बविच्छेदनं। बान्धवाः, एता अस्वास्थ्य, मानसिक तनाव, प्रक्षोभः, टेन्शन, डिप्रेशन। कोरोना आगता, डिप्रेशन द्वारा कति जनाः आत्महत्यां कृतवन्तः। उद्योगः न लब्धः, आत्महत्यां कुर्वन्ति। परीक्षायाम् अंकाः 94, 95, 99, 99.99 कट ऑफ DU मध्ये 99। एक अंकः न्यूनः लब्धः, आत्महत्यां करोति छात्रः। एतादृशी अवस्था इदानीं मानसिकक्षोभः। बान्धवाः, एतेषां सर्वेषां निवारणार्थं संस्कृतं प्रति एव आगन्तव्यम्। उदाहरणार्थं नरेन्द्र मोदी वर्यः विश्वराष्ट्रसंस्थायां प्रथमभाषणे, तदा सः विश्वनायकः न आसीत्, तदा सः खलनायकः आसीत्। गोध्रा नरहन्तकः इति एव तस्य प्रतिबिम्बः आसीत् विश्वे। तादृशः मोदी 2014 विश्वराष्ट्रसंस्थायां प्रथमभाषणे उपस्थापितवान्। मानसिकक्षोभ, आत्महत्या, कुटुम्बविच्छेदनम्, एतस्य पृष्ठे मानसिक असन्तुलनम् अस्ति। तदर्थं योगः, प्राणायामः, विश्वयोग दिवसः आचरितव्यः इति। 174 countries supported। यत्र वयं गन्तुं न शक्नुमः, चैना सेकेण्ड् इट्, सौदी अरेबिया, यवनदेशेषु, विश्वस्य विभिन्नदेशेषु योगः। संस्कृतं न इच्छामः, योगम् इच्छामः। शक्यते किम्?
योगः केवलम् एक्सर्सैस् अस्ति किम्? अष्टाङ्गयोगः, योगः चित्तवृत्तिनिरोधः, योगः मनः प्रशमनोपायः, एकैकसूत्रम् अपि पाठनीयं खलु। इदानीम् आयुर्वेदः शारीरिक स्वास्थ्यदृष्ट्या विश्वे सर्वत्र आयुर्वेदः आगम्यमानः अस्ति। विश्व आयुर्वेद मेला गतवर्षे दुबै मध्ये जातः। रशिया मध्ये आयुर्वेदः जनप्रियः जायमानः अस्ति। बान्धवाः, विश्वसमस्यानां परिहारार्थम् अन्ते एकम् उदाहरणं ददामि। अब्दुल कलाम वर्यः ग्रीस् देशं गतवान् आसीत्। स्वागतार्थं पेपेलियस् ग्रीस् देशस्य अध्यक्षः आगतवान् आसीत्। विमानस्थानके अध्यक्ष महोदय भवते यवनदेशे स्वागतम् इति सः संस्कृतेन उक्तवान्। कलाम वर्यः चकितः। अनन्तरं डिन्नर् भोजनकूटे तस्य 12 निमेषाणां भाषणं 10 निमेषाः संस्कृतम् एक्स्टेम्पोर् अदृष्ट्वा संस्कृतेन वदति। अब्दुल कलाम वर्यः तं पृष्टवान्, भवान् संस्कृतं कुत्र पठितवान्, कथं पठितवान्? सः उक्तवान्, अहं यदा छात्रः आसं ग्रीक् मम मातृभाषा, प्राचीन ग्रीक् मृतभाषा, प्राचीन ग्रीक् पठनीया इति मम इच्छा जागृता। तदा ग्रीस् देशे प्राचीन ग्रीक् कुत्रापि अध्ययनं न चलति, जर्मनीं गच्छतु इति उक्तवन्तः। जर्मनीम् अहं गतवान् 6 मासानां कोर्स् प्राचीन ग्रीक् पठितुं। तत्र मम प्राध्यापिका शिक्षिका उक्तवती, भवान् संस्कृतं पठतु, भवान् संस्कृतं पठति चेत् यू कैन ईजिली फॉलो एन्शियंट ग्रीक। संस्कृतं पठति चेत् ग्रीक भाषां सरलतया भवान् अवगन्तुं शक्नोति। अहं संस्कृतस्य कोर्स् अपि जर्मनी देशे तदपि स्वीकृतवान्। I can speak, I can write and read Sanskrit. बान्धवाः, ग्रीक भाषा, जर्मन भाषा, फ्रेंच भाषा, नरेंद्र मोदी वर्यः अत्र ईरान देशस्य अध्यक्षः भारतं यदा आगतवान् आसीत्, सः मोदी वर्यं पृष्टवान्, अस्माकं भाषा तु पर्शियन् अस्ति, पर्शियन् तथा संस्कृत भाषा संबन्धं भवान् जानाति वा इति सः पृष्टवान्। मोदी वर्यः न, अहं न जानामि। तदा सः उक्तवान्, एतस्मिन् विषये एक सेमिनार् भवतु। टेहरान विश्वविद्यालये सेमिनार् आयोजिता, यत्र पर्शियन् भाषा तथा संस्कृत भाषा संबन्धः इति। संस्कृत भारती पक्षतया वयं 4 जनान् वयं प्रेषितवन्तः। यस्य पर्शियन् अध्ययनमपि अस्ति, संस्कृत अध्ययनमपि अस्ति। बान्धवाः, विश्वजनाः, विभिन्न भाषाभाषी जनाः, संस्कृत has contributed to every language. मासद्वयपूर्वम् एकं लेखं पठितवान्, मैंडरिन, चीनी देशस्य भाषा। मैंडरिन भाषायां कति सहस्र संस्कृत शब्दाः सन्ति इति ते लेखं लिखितवन्तः। बान्धवाः, विश्वभाषाणां सामरस्यार्थं संस्कृतं, वैश्विक सामरस्यार्थं संस्कृतम्। अस्माकं दृष्टिः अस्ति अखण्डमण्डलाकारं व्याप्तं येन चराचरं। किमर्थम् उक्तम्? अत्र व्यक्तिः इति एकमण्डलं न, समाजः इति द्वितीय समानान्तरमण्डलं न, प्रकृतिः सृष्टिः इति इतोपि एकमण्डलं न, अखण्डमण्डलाकारम्। इट् इस् ए कण्टिन्यूयस् सर्कल्। तत्र व्यक्तिः प्रथमबिन्दुः, ततः अग्रे गच्छति चेत् तस्य एव विकासः समाजः, समष्टिः, तस्य एव विकासः सृष्टिः, प्रकृतिः, तस्य एव विकासः परमेष्टि इति। व्यष्टिः, समष्टिः, सृष्टिः, परमेष्टि इति परस्पर सम्बन्धः, वर्गसङ्घर्षः नास्ति।
अत्र सर्वसमावेशकत्वम् अस्ति। संस्कृते सर्वसमावेशकत्वम् अस्ति इति कारणेन भारतीयाः सर्वसमावेशी जनाः। अत्र एषः एव मार्गः इति नास्ति, एषः अपि मार्गः। सर्वदेव नमस्कारः केशवं प्रति गच्छति। सर्वदेवाः, भवान् कति 33 कोटि इति वदन्ति। केवलं 33 कोटि मनुष्याः न, प्रकृतिः, वृक्षः अपि देवः, गंगा अपि माता, पृथ्वी अपि माता इति सर्वम् अपि सर्वत्र दैवत्वं वयं दृष्टवन्तः इति कारणेन भारतीयानां रक्ते केवलं सहिष्णुत्वं न, सर्वपन्थ समादरभावः। सहिष्णुता इत्युक्ते किम्? I don't like it, किन्तु I tolerate it. अहं न इच्छामि, भवतः मार्गः सम्यक् नास्ति, किन्तु I tolerate it. तद् सहना, सहिष्णुता। भारते सहिष्णुता न। मम एकः मार्गः अस्ति, श्रेष्ठः मार्गः, भवतः मार्गः सः अपि श्रेष्ठः मार्गः। तदर्थं यवनाः आगतवन्तः, मुस्लिम्स्, तेषां कृते अपि वयं गौरवेण दृष्टवन्तः। यवनानां मारणकारणेन पर्शियन्, पार्सी जनाः आगताः, तान् अपि वयं गौरवेण दृष्टवन्तः। क्रैस्तवाः आगतवन्तः, तान् अपि वयं गौरवेण दृष्टवन्तः। क्रैस्तवानां मारणकारणेन यहूदी जनाः, इस्रेली जनाः आगताः, तेषां कृते अपि तेषां सैनगाग् निर्माणार्थं वयं स्थानं दत्तवन्तः। इत्युक्ते सर्वेपि अस्माकं वसुधैव कुटुम्बकम् इति यदस्ति केवलं श्लोक पुस्तकेषु एव न, जनानां रक्ते, निरक्षर ग्रामीणानां रक्ते अपि अस्ति। बान्धवाः, एतादृश विषयाणाम् अध्ययनं भवेत्। तदर्थम् अस्माकं पाठ्यक्रमः तादृशः स्यात्। आपर्चुनिटीस्, IIT जनाः पृच्छन्तः सन्ति अस्माकं कृते संस्कृतस्य किं किम् इण्डियन् नालेज् सिस्टम्। इदानीं नूतनशिक्षानीतौ इण्डियन् नालेज् सिस्टम् नाम्ना वयं सर्वं योजयितुं शक्नुमः। एतादृश पाठ्यक्रमः आवश्यकः, भवन्तः निर्मीय यच्छन्तु। हिमाचलस्य केन्द्रीय विश्वविद्यालयस्य कुलपतिः इदानीं न, 5 वर्षपूर्वं संस्कृतभारतीं पृष्टवान्। महोदय, विभिन्न स्ट्रीम्स् संस्कृतमाध्यमेन पाठयितुं पाठ्यक्रमरचना, मैथमेटिक्स् संस्कृतमाध्यमेन वयं तद् प्रारम्भं कुर्मः। मैथमेटिक्स् संस्कृतमाध्यमेन, हिस्टरी MA संस्कृतमाध्यमेन, तस्य अनुवादं कृत्वा, पाठ्यक्रमस्य अनुवादं कृत्वा यच्छन्तु। अवसराः सन्ति। स्वर्णवृष्टिः पतन्ती अस्ति। अस्माकं छादर्, छिन्नं छादर् अस्ति। बान्धवाः, संस्कृतज्ञाः वयं तादृशम् इदानीं विश्वविद्यालयत्रयस्य उत्कर्षकार्यक्रमः एषः। वयं मिलित्वा प्रयासं कुर्मः। अस्माकं छात्राः, रिसर्च् छात्राः तादृशविषयान् स्वीकृत्य रिसर्च् कुर्मः। अध्यापकाः, विभिन्नशिक्षावेत्ताः तादृशपाठ्यक्रमस्य रचनां कुर्मः। आधुनिकजनाः संस्कृतं प्रति आगच्छन्तः सन्ति, ते ग्रहणीयाः। नो चेत् नौ आर् नेवर्। भविष्यं संस्कृताश्रितमेव, संस्कृतज्ञानां भविष्यं, भारतस्य भविष्यं तथा विश्वस्य भविष्यं संस्कृताश्रितं, संस्कृताश्रिता इत्युक्त्वा विरमामि। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमहामुखं मन्ये। वन्दे संस्कृतमातरम्। वन्दे